वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरति प्रोफेसर किशोर चंद्र पाढ़ी। इदं प्रथमं पत्रं ग्रंथस्य नाम भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखर ग्रंथस्य संज्ञा प्रकरणस्य सूत्रद्वयम् एकं वार्तिकं च समाश्रित्य अयं पाठः प्रचलति। तत्र रुलु वर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकं, नाझलौ इति सूत्रम्, अणुदित सवर्णस्य च प्रत्ययः इति सूत्रं च आश्रित्य व्याख्यानं क्रियते। अधुना प्रथमं रुलु वर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकम् आलोच्यते। आदौ उपक्रमः शब्दानाम् अनुशासनाय पाणिनिना सूत्राणि प्रणीतानि। कालांतरे अनेकेषां शब्दानां नियन्त्रणं पाणिनिसूत्रेण न जातं, यतः समयस्य प्रवाहानुसारेण केषाञ्चित् शब्दानां परिवर्तनं सञ्जातम्, एवं च कचित् नूतनाः शब्दाः प्रयोगाश्च भाषायां संगृहीताः। अतः न केवलं सूत्रेण एव पदानां सिद्धिर्भवति, अपितु पदसिद्धिनिमित्तं सूत्रवृत्ति वार्तिक परिभाषाणामपि आवश्यकता अस्ति। येषां प्रयोगाणां साधुत्वं पाणिनिसूत्रैः न जातं, ये च प्रयोगाः तदुत्तरवर्तिनि काले प्रचलितासन्, तेषां साधुत्वप्रदर्शनाय कात्यायनेन यथास्थलं वार्तिकानि विरचितानि। वार्तिकलक्षणं भवति उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा विचक्षणा। तुल्यस्य प्रजतनं सवर्णम् इति सूत्रेण रेल् रे वर्णयोः सवर्णसंज्ञा न प्राप्नोति, यतः द्वयोः उच्चारणस्थानं भिन्नम् अस्ति। ऋकारस्य उच्चारणस्थानं मूर्धा, ऋकारस्य उच्चारणस्थानं दन्ताः। उभयोः सवर्णसंज्ञाभावे हत्रेल् इत्यत्र इष्टस्य दीर्घस्य सिद्धेर्न भवति। अतएव ऋकारयोः सवर्ण विधिः इति वार्तिकं भाष्ये पठितं। दीक्षितेन सिद्धान्तकौमुद्यां रेल्वे वर्णयोः मिथः सावर्ण्यं वाच्यम् इति लिखितम्। अधुना वार्तिकार्थः उपस्थाप्यते। आच आच इति विग्रहे इतरेतर योग द्वन्द्वे रलौ इति रूपम्। ऋशब्दस्य च प्रथमा विभक्तौ एकवचने आ इति रूपम्। ऋषु ऋषु इति अलौकिक विग्रहे समासे सुपधातु प्रातिपदिकयोः इति सूत्रेण सुप्लुकि, ततः द्विवचने रे रे औ इति स्थिते
ऋतोंगी सर्वनामस्थानयोः इति सूत्रेण गुणे लपरत्वे रि अल् औ इति जाते ऋकारस्य इकोजनचि इति सूत्रेण यणादेश विधाने रलौ इति रूपं निष्पन्नम्। रलौ च तौ इति विग्रहे कर्मधारय समासे ऋत्यकः इति सूत्रेण प्रकृति भावे च रुलु वर्णौ तयोः रुलु वर्णयोः इति पदं सिद्धं भवति। नागेश भट्टस्य मते तु आच रु ऋवर्णश्च इति ऋ ऋवर्णौ ऋ ऋत्यत्र ऋत्यकः इति प्रकृति भावे यणादेशो न भवति। अनेन वर्तिकेन ऋकाल ऋकारयोः सवर्ण संज्ञा विधीयते। वार्तिक स्वीकारे ऋकार उपदेशो व्यर्थः इति शंका उत्थाप्यते। ऋ ऋवर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिक स्वीकारे ऋकार ऋकारयोः सावर्ण्यात् ऋकारेण एव ऋकारस्यापि ग्रहणं भवति। अतः वर्णसमाम्नाये ऋकारस्य उपदेशे ऋकारस्यापि बोध भवेत्। तथा च वर्णसमाम्नाये पुनरपि ऋकार उपदेशो व्यर्थः स्यात् इति शंका उदेति। अत्र समाधानं क्रियते। वस्तुतः ऋकारस्य ज्ञानाय एव वर्णसमाम्नाये ऋकारस्य पाठः कृतः। वर्णसमाम्नाये ऋकारस्य उपदेशाभावे ऋकारस्य असद्भावाशंकया ऋ ऋ वर्णयोः इति वार्तिकस्य वाक्यार्थबोध एव न स्यात्। वाक्यार्थबोधं प्रति पदपदार्थ उपस्थितिः कारणं भवति। ऋकार ऋप रूप पदार्थस्य उपस्थिति अभावात् वाक्यार्थबोध न स्यात्। बोधाभावे वार्तिकारंभो व्यर्थः। अतः वर्णसमाम्नाये ऋकारस्य पाठः आवश्यकः। अनुपदिष्टस्य असत्वम् एवं सूत्रे भाष्ये ध्वनितम्। अनुपदिष्टस्य असत्वम् इति पाख्ये भाष्य प्रमाणं समुपस्थाप्यते। शं युक्तयन्ता इत्यत्र मकारस्य अनुस्वारे ततः बापदान्तस्य इति सूत्रेण परसवर्णे सयन्ता इति रूपं सिद्धं भवति। अत्र अणोदित सूत्रबलात् यकारद्वयस्य एकमात्रिकस्य हल ग्रहणेन ग्रहणात् हलद्वयाभावात् हलद्वय निमित्तिका हलोरन्तरा संयोगः इति सूत्रेण संयोग संज्ञा न प्राप्नोति इति भाष्ये शंका उत्थापिता। एवं च एकमात्रिकस्य व्यंजनस्य वर्णसमाम्नाये अनुच्चारितत्वात् सत्ताविरहिणो ज्ञानस्य ग्रहणाभावात् मात्रिकस्य व्यंजनस्य अणपदेन ग्रहणं न भवति इति भाष्ये समाहितम्। वार्तिकोक्त सावर्णस्य अनित्यत्वं प्रतिपाद्यते। ऋकारस्य ऋकारेण सह सावर्ण स्वीकारे गुरु अनृतो अनन्तस्यपि एकैकस्य प्राचाम् इत्यनेन ऋकार भिन्नस्य ऋकारस्य विधीयमानः प्लुतः न प्राप्नुयात्। यतः ऋकार ग्रहणेन ऋकारस्यापि ग्रहणात्
ऋभिन्नत्वं नास्ति। तथा च क्लिप्तशिख इत्यत्र ऋभिन्नत्वाभावात् प्लुतो न स्यात् इति शंका आयाति। वस्तुतः गम्लो गतौ इत्यत्र ऋकारस्य ओण्ड्रु अपनयन इत्यत्र ऋकारस्य च भिन्न रूपानुबन्धकरणे प्रयोजनाभावात् एकेन एव अनुबन्धनेन निर्देशः करणीयः स्यात्। भिन्नानुबन्ध निर्देश सामर्थ्यात् वार्तिकस्य अनित्यत्वं कल्प्यते। सावर्ण्यम् अनिष्टस्थले नेष्यते इति स्वीकारे न दोषः। क्लुप्तशिख इत्यत्र प्लुतस्य इष्टत्वात् सावर्ण्यग्रहण स्वीकारात् प्लुतः सिद्धः। एवं प्रकारेण वार्तिकस्य अर्थः उपस्थापितः, व्याख्यानं संपन्नम्। अधुना पाठ्यस्य सारः उपस्थाप्यते। ऋलिवर्णयोः मिथस्सावर्ण्यं वाच्यम् इति एकं वार्तिकम्। अच अच इति द्वन्द्वसमासे रलौ इति, रलौ च तौ इति कर्मधारय समासे ऋलिवर्णौ तयोः ऋलिवर्णयोः इति। नागेशमते आश्च ऋवर्णश्च इति ऋवर्णौ अत्र ऋत्यकः इति सूत्रेण प्रकृतिभावः, अतः यणादेशो भवति। ऋवर्णयोः सावर्ण्येऽपि ऋकारस्य बोधाय सूत्रे ऋकारस्य पाठः कृतः वर्णसमाम्नाय। वार्तिकोक्त सावर्ण्यम् अनित्यम्, इष्टस्थले एव सवर्णसंज्ञा इष्यते, अतः क्लुप्तशिख इत्यत्र प्लुतः सिद्धः। अधुना नाज्झलौ इति सूत्रम् आश्रित्य व्याख्यानं क्रियते। आदौ उपक्रमः। तुल्यस्य प्रदत्तं सवर्णम् इति सूत्रेण सवर्णसंज्ञा विधीयते। उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्द्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। अतः अकार हकारयोः ईकार शकारयोः ऋकार सकारयोः ऋकार सकारयोश्च मिथः सावर्ण्यं प्राप्तमिति सिद्धांत कौमुद्यां दीक्षितेन प्रोक्तम्। अर्थात अकार हकारयोः कंठस्थानं विवृत प्रयत्नः, ईकार शकारयोः तालुस्थानं विवृत प्रयत्नः, ऋकार सकारयोः मूर्धास्थानं विवृत प्रयत्नः, ऋकार सकारयोः दन्तस्थानं विवृत प्रयत्नः। तेन परस्परं सवर्णसंज्ञा प्राप्ता, परन्तु अत्र सवर्णसंज्ञा न इष्टा। अतः तस्य प्रतिषेधार्थं नाज्झलौ इति सूत्रं प्रणीतं पाणिनिना। स्वरव्यञ्जनयोः अज्झलोः सवर्णसंज्ञा निषेधः अस्य सूत्रस्य कार्यम्। एकारस्य केवलं तालुस्थानकत्वम्, ओकारस्य केवलम् औष्ठस्थानकत्वम् इति ब्रह्मरुच प्रातिसाख्ये प्रतिपादितम्। तेन एकार सकारयोः उकार उपपध्मान्ययोः परस्परं सवर्णसंज्ञा प्राप्नोति। तत्प्रतिषेधाय अपि नाज्झलौ सूत्रम् आवश्यकम् इति नागेशेन लघुशब्देन्दुशेखरे प्रतिपादितम्। नाज्झलौ इत्यस्य स्थाने नाक्सलौ इति सूत्रन्यासो न युक्तः इति प्रतिपाद्यते। अधुना यदि अकार हकारयोः इकार सकारयोः ऋकार सकारयोः ऋकार सकारयोः एव सवर्णसंज्ञा प्राप्नोति, तदा अच इत्यस्य स्थाने
अकीति वक्तव्यं स्यात्। यतः अ इ रि लि एषां चतुर्णाम् अक् प्रत्याहारे ग्रहणं भवति। तथैव ह श श श इत्येषां सल प्रत्याहारे सन्निवेशनम् अस्ति। अतः हल् इत्यस्य स्थाने शल इत्येव वक्तव्यं स्यात्। तथा च नाज्झलौ इति सूत्रस्य स्थाने नाक्सलौ इति सूत्रं करणीयम् इति शंका जाता। वस्तुतः एतादृशन्यासो न समीचीनः। नाक्सलौ इति एवं सूत्रकरणे तु अक् प्रत्याहारे एकारस्य ओकारस्य च पाठाभावेन पूर्वोक्तरीत्या प्राप्तायाः सवर्णसंज्ञायाः निषेधो न स्यात्। अतः नाक्सलौ इति न्यासो न युक्तः। नाज्झलौ इति सूत्रं व्यर्थम् इति शंका उपस्थाप्यते। हकारोकारयोः परस्परं सावर्णे हकार ग्रहणेन अकारस्यापि ग्रहणं स्यात्। तथा च रामो अस्ति इत्यादौ हसि च इत्यनेन एव उत्वं सिद्ध्यति। अतः रो रो अप्लुतात् प्लुते इति सूत्रं व्यर्थं स्यात्। तत्सूत्रारंभ सामर्थ्यात् अज्झलोः सावर्ण्यं न प्राप्नोति इति ज्ञाप्यते। तथा च नाज्झलौ इति सूत्रं व्यर्थम् इति शंका आगच्छति। अधुना समाधानं क्रियते। वस्तुतः इयं शंका न करणीया। हकार भिन्ने स्वसवर्णे परस्मिन् सति ह्रस्वाकारात् परस्य यो उत्वं स्यात् चेत् तदा परस्मिन् ह्रस्वत्व विशिष्टे अकारे सत्येव इति नियमबोधनाय अतो रोरः इति सूत्रं चरितार्थम्। तेन स्वः आगन्त इत्यादौ हकारस्य आकारेण सह सावर्ण्य अभावात् उत्वं न भवति। अधुना सूत्रार्थः विवेच्यते। अत्र सूत्रे पदद्वयम् अस्ति। न आज्झलौ इति पदच्छेदः आश्च आश्च औ दीर्घप्लुतयोः दीर्घे आ इति प्रातिपदिकाद् वृद्धौ औ इति रूपम्। आभ्यां सहितः आसहितः कर्तृकरणे कृता बहुलम् इति सूत्रेण समासः। आसहितश्चासौ अच्छेति आच् आच्च हल् च इति आज्झलौ। तुल्यस्य सूत्रात् सवर्णम् इति अनुवर्तते। तच्च द्विवचनेन पुल्लिङ्गत्वेन च विपरिणम्यते। तथा च आच् हल् च इतौ मिथः सवर्णौ नस्तः दीर्घाकारेण प्लुताकारेण वर्णसमाम्नाय पठितेन अकारादिस्वरेण च सह हल् वर्णानां सवर्णसंज्ञा स्यात् इति सूत्रार्थः सम्पन्नः। हलाम् अचां च परस्परं सवर्णसंज्ञा निषिध्यते। नाज्झलौ सूत्रे आकार प्रश्लेषः इति विषयः उपस्थाप्यते। अच्पदेन वर्णसमाम्नाये पठितस्य ह्रस्वाकारस्य एव ग्रहणं भवति। यतः नाज्झलौ इति सूत्रस्य अर्थबोधसमये
अणुदित सवर्णस्य चा प्रत्यय इति सूत्रस्य वाक्यार्थबोधो न जातः। एवंच अणुदित सूत्रेण दीर्घाकारादीनां ग्रहणं न स्यात्। अतएव न स्वस्मिन् न स्वांगे इति भाष्यकृता उक्तम्। तथा च आकार हकारयोः सावर्ण्य निषेधः नाज्झलौ सूत्रेण नैव भविष्यति। अतएव आकार हकारयोः सावर्ण्यवारणाय नाज्झलौ सूत्रेण आकार प्रश्लेषः अंगीकृतः। तत्र दीर्घाकारस्य प्लुताकारस्यापि प्रश्लेषः स्वीकृतः। आकार प्रश्लेषे प्रमाणं दीयते अधुना काल समय बेलासु तुमुन् इति सूत्रे बेलासु इति निर्देशः आकार प्रश्लेषे प्रमाणम्। यदि आकार हकारयोः सवर्ण संज्ञा भवेत् तदा बेलासु इत्यत्र आ इत्यनेन हकारस्य ग्रहणे हकारस्य अस्त्वात् एवं च इण्त्वात् हकारस्य इण्त्वात् आदेश प्रत्ययोः इति सूत्रेण सकारस्य सत्वादेशः स्यात्। एवं च बेलासु इति अनिष्ट प्रयोगः प्रसज्येत, अर्थात दन्त्य सकारस्य स्थाने मूर्धन्य सकारादेशे सह जातः। अतः दीर्घाकारस्य प्रश्लेषं स्वीकृत्य सावर्ण्य निषेधे शत्वं न भवति। आज्झलौ इत्यत्र कथं द्विवचन उपपत्तिः भवति इत्यस्मिन् विषये विचारः उपस्थाप्यते। अत्र आकारस्य प्रश्लेष स्वीकारे आ अच् हल् इत्येषां त्रयाणां समासे अनेकत्वात् बहुवचन निर्देशः करणीयः। कथम् आज्झलौ इति द्विवचन निर्देशः कृतः पाणिनिना इति शंका जाता। आच अच्च हल्च इति द्वन्द्वे सति बहुवचनं प्रसज्येत। अतः द्वन्द्व समासं विहाय आदौ मध्यम पदलोपि समासः प्रदर्शितः। तथा च सिद्धांत कौमुद्याः वृतौ आकार सहितो अच् आच् इति लिखितम् अस्ति। यद्यपि आच्च अच्च इति अन्वयोः समाहार द्वन्द्व समासं विधाय ततः हल पदेन सह इतरेतर द्वन्द्वे द्विवचनस्य उपपत्तिः स्यात्, तथापि समाहार द्वन्द्वे द्वन्द्वाच्युदसहन्तात् टच् इत्यनेन टच् प्रत्यये आच इति रूपं स्यात्। तस्य हल पदेन समासे चकारे अकारः श्रूयेत। यद्यपि अच्च हल्च इति विग्रहे समाहार द्वन्द्वे कृते ततः आकारेण सह इतरेतर योग द्वन्द्व समास विधाने अन्ते चकारस्य अभावात् टच् प्रत्ययः न प्राप्नोति। एवं च द्विवचनम् अपि उपपद्यते, तथापि अत्र पक्षे आकारस्य हल्भिरिव अज्भिरपि सवर्ण संज्ञायाः प्रतिषेधः प्राप्नोति। अज्भि सह आकारस्य सवर्ण संज्ञा इष्टा भवति। अतएव हलाचां हल्भि सह प्रजत्न भेदात्
सावर्ण्यभावं प्रदर्श्य सूत्रमिदं प्रत्याख्यातं। नाज्झलौ सूत्रस्य प्रयोजनम् उपस्थाप्यते। दधियुक्त हरति, दधियुक्त शीतलम, दधियुक्त षष्ठम, दधियुक्त सांद्रम इत्यादिषु दधि शब्द इकारस्य हकारे शकारे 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 च सवर्ण संज्ञायां यणादेशः प्राप्नोति। अनेन सूत्रेण अज्झलोः सवर्ण संज्ञायाः प्रतिषेधे यणादिकार्यं न भवति। अचङ्मत्वा किमपि कार्यं न करणीयं। दधियुक्त शीतलम इत्यत्र शकारम अचम ईकारम मत्वा सवर्ण दीर्घो न जातः। यत एतेषु परेषु इति उक्तम सिद्धांत कौमुद्यां तत्तु उपलक्ष्यणम्। परेषु इति विद्यमानेषु इति उपलक्ष्ययति। तथा च दधि हरति, दधि शीतलम इति एतद् पदद्वय प्रयोजन प्रदर्शन अपेक्षया एकस्मिन्नेव पदे हरति इत्यत्र हकार अकारयोः सावर्णे, शीतलम इत्यत्र सकार इकारयोः सावर्णे च दीर्घरूपदोषः प्राप्नोति। तद्वारणमपि नाज्झलौ सूत्रस्य कार्यम्। सूत्रस्य अभावे हकारादीनाम् अच्त्वं स्यात् इति एका पंक्तिः सिद्धान्तकौमुद्यां वर्तते। अस्याः आशयः विवेच्यते। अज्झलोः सवर्णसंज्ञा प्रतिषेधाय यदि नाज्झलौ इति सूत्रं न क्रियेत तर्हि दीर्घादीनामिव हकारादीनामपि अणुदित सूत्रेण अच्त्वं स्यात्। वर्ण समाम्नाये ह्रस्वाकार इकार उकार ऋकाराणां पाठो विद्यते। एवंच अणुदित सूत्रेण दीर्घादीनाम् अकारादीनां ग्रहणं भवति। तथा च अकार हकारयोः सावर्ण्य स्वीकारे हकारस्यापि अच्त्वं स्यात्। अच्त्वस्य अधर्मतया शास्त्र सहस्राणापि हकारादीनाम् अच्त्वं दुरुपपादम् इति शङ्कायाति। वस्तुतः ब्रुतौ अच्त्वं स्यात् इत्यस्य अच्पदग्राह्यम् इति अर्थः। अधुना उच्चारित एव शब्दो अर्थं प्रत्यायति नानुच्चारितः इति न्यायम् आधृत्य प्रत्याहारेण बोध्येषु द्वितीयादिवर्णेषु अपि अणुदित सूत्रस्य प्रवृत्तिः स्वीकृता। समाधानमिदं व्यक्तिपक्षे एव। जातिपक्षे तु इत्व सकारत्व जातेः भेदादेव दोषभावात् नाज्झलौ सूत्रस्य आवश्यकता नास्ति। इत्थं नाज्झलौ इति सूत्रं व्याख्यातम्। अधुना पाठ्यांशः उपस्थाप्यते। नाज्झलौ इति सवर्णसंज्ञा निषेध सूत्रं केषांचित् मते परिभाषा सूत्रम् अपि। आश्च वाश्च औ आभ्यां सहितः आसहितः आसहितः चासौ अच्चेति आच् आच्च हल् च आज्झलौ नो आज्झलौ नाज्झलौ। नाज्झलौ सूत्रे आकार प्रश्लेषः स्वीकृतः। आकार प्रश्लेषे काल समय बेड़ासु तुमुनीति सूत्रे बेड़ासु इति निर्देशः प्रमाणम्। हलाम अचाम च परस्परं सवर्ण संज्ञा निषिध्यते अनेन सूत्रेण। अज्झलौः सवर्ण संज्ञा प्रतिषेधे दधि हरति, दधि षष्ठम, दधि सांद्रम इत्यादिषु यणादिकार्यं न भवति।
यदि नाज्झलौ इति सूत्रम न स्यात् तदा हकारादीनाम अच्त्वं प्राप्नुयात्। अधुना अणुदित सवर्णस्य चा प्रत्ययः इति सूत्रम आलोच्यते, व्याख्यायते। आदौ उपक्रम तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्ण संज्ञा विधीयते। ययोः वर्णयोः उच्चारणस्थानम् आभ्यन्तर प्रयत्नश्च उभौ तुल्यौ भवतः तयोः सवर्ण संज्ञौ स्तः। तेन त्यदादिनामः इति सूत्रेण विधीयमानः अकारः तस्य सवर्णं गृह्णाति। एतत्तु न इष्टम्। दधि आनय इत्यत्र आकारस्य वर्णसमाम्नाये पाठाभावात् तस्य अच्त्वं नास्ति। अतः इको यणचि इति सूत्रेण ईकारस्य जनादेशो न प्राप्नोति। एवंच शुद्धि उपास्य इत्यत्र दीर्घ इकारस्य इक्त्वाभावात् यणादेशोऽपि न स्यात्, परन्तु एतदस्माकम् इष्टं भवति। एवंच सवर्णसंज्ञकवर्णानां सवर्णस्य ग्रहणाय अणुदित सवर्णस्य चा प्रत्ययः इति सूत्रं विरचितं पाणिनिना। एतत् सूत्रं ग्रहणकसूत्रनाम्ना अथवा ग्राहकसूत्रनाम्ना प्रसिद्धम्। गृह्णन्ति स्वसवर्णान् अकारादीन् बोधयन्ति इति ग्रहणम्। अनुकंपितं ग्रहणं ग्रहणं ग्रहणकम् इति। ग्रहणकशास्त्रम् अणुदित सूत्रं सर्वान् सवर्णवर्णानाम् अनुकंपां विधाय बोधयति। अथवा गृह्यन्ते स्वसवर्ण अनेन इति ग्रहणम्। अतः स्वार्थिक प्रत्यये ग्रहणकं पदं निष्पन्नम्। ग्रहणकशास्त्रम् अणुदित सूत्रम् इति प्रसिद्धम्। अधुना सूत्रार्थः विविच्यते। पंचपदात्मकम् इदं सूत्रम् अण् प्रथमान्तम् उदित प्रथमान्तम् सवर्णस्य षष्ट्यन्तं पदं च इति अव्ययपदम्। अप्रत्ययः प्रथमान्तम् उतिति उत इत् यस्य स उदित ते उदितः। प्रतीयते विधीयते इति प्रत्यय। न प्रत्ययः अप्रत्ययः अभिधीयमानः इति अर्थः। अत्र प्रत्ययपदं न प्रत्ययसंज्ञकपरं किन्तु विधीयमानपरम् इति दीक्षितस्य मतम्। तथा च विधीयमानभिन्नः अण् उदित च सवर्णस्य बोधकः। अर्थात् यत्र सूत्रे अण् विधीयमानः अर्थात् विधेयः न भवति तत्र अण् प्रत्याहारस्थाः वर्णाः स्वसवर्णान् गृह्णन्ति। यथा इको जणचि सूत्रे इक् अभिधीयमानो भवति उद्देश्यत्वात्। अतः इ उ रि ऋ इत्यादि वर्णाः तेषाम् अष्टादश भेदं बोधयन्ति। तेन शुद्धि युक्त उपास्यः इत्यत्र दीर्घ इकारस्य स्थाने यणादेशः सिद्ध्यति। एवंच सनासंसभिक्ष्य ऊः इदमः इस् त्यदादिनामः आर्धधातुकस्य इड्वलादेः इत्यादौ विधेये सवर्णग्रहणं न भवति। उदिच्च इत्यत्र अप्रत्ययः इति न संबध्यते।
तथा च विधीयमानो अविधीयमानः सर्वोऽपि उदित सवर्णग्राहको भवति। चोहुकुः इत्यादौ विधीयमानेऽपि उदितकरण सामर्थ्यात् जगाद इति रूपं सिद्ध्यति। तथा च अविधीयमानो अणुदित च सवर्णस्य संज्ञा स्यात् इति सूत्रार्थः फलते। अधुना अणुदित सूत्रस्य संज्ञा सूत्रत्वम् इति प्रतिपाद्यते। संज्ञा सूत्रमिदं, परन्तु सूत्रे विधेयस्य उल्लेखः नास्ति, अतः संज्ञा संज्ञी भावो न युज्यते। एवं च संज्ञाभूतस्यापि अणः पूर्वं निर्देशेन विरुध्यते, यतः उद्देश्यस्य प्राथम्येन निर्देशः सर्वमतसिद्धः इति। अतएव नागेशेन समाहितं यत् अणम् उद्दिश्य सवर्णबोधकता अत्र विधीयते। सवर्णस्य बोधकं भवति इत्यर्थः। बोधकपदम् अध्याहृत्य अणाम् उद्दिश्य स्ववर्णबोधकस्य विधानं भवति। अतः इदं संज्ञासूत्रम् इति निश्चीयते। दीक्षितमते प्रत्ययपदार्थः विविच्यते। दीक्षितमते प्रत्ययपदं न प्रत्ययसंज्ञकपरम्। यदि प्रत्ययसंज्ञकं स्यात् तर्हि प्रत्ययपदेन आगम आदेशानां ग्रहणं न स्यात्। एवं च आगम आदेशानां सवर्णग्राहकत्वं न सिद्ध्यति। आगम आदेशानामपि संग्रहाय प्रत्ययपदं प्रतीयते विधीयते इति विग्रहे निष्पन्नं विधीयमानस्य बोधकम् इति सिद्धान्तकौमुद्यां दीक्षितेन प्रतिपादितम्। परन्तु नागेशमते कः प्रत्ययपदार्थः इति विविच्यते। नागेशमते प्रत्ययपदं प्रत्ययसंज्ञकपरम्। दीक्षितेन प्रत्ययपदस्य विधीयमानो अर्थः प्रदर्शितः। तादृशः अर्थः अष्टाध्याय्यं न कुत्रापि दृष्टः। एवं च भाष्यकारादिभिः प्रदर्शितेन समाधानेन साकम् अस्य विरोधो भवति। आगम आदेशादीनां ग्रहणाय भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषा ज्ञापिता भाष्ये। सूत्रे अप्रत्ययग्रहणेन एकदेश अनुमत्या भाव्यमानो अण् सवर्णान् न गृह्णाति इति परिभाषां ज्ञापयति। भाव्यमानः नाम विधीयमानः। विधीयमानस्य च प्रत्यय आगम आदेश त्रय रूपत्वात् लक्ष्य सिद्धिर्भवति। अतएव नागेशमतं समीचीनं प्रतिभाति। अधुना दीक्षितमतस्य खंडनं विधीयते। प्रत्ययपदस्य विधीयमानार्थकत्वं न युक्तम्। प्रतीयते विधीयते इत्यर्थे प्रत्ययपदं यह न यौगिकम्। एवं च अनया व्युत्पत्त्या प्रत्ययपदेन भाव्यमानमात्रस्य संग्रहो न कर्तव्यः। यदि एतादृश अर्थः अंगीक्रियेत तदा टीत् कीत् मित्सु उपसंख्यानम् इति वार्तिकम् असंगतं स्यात्।
प्रत्ययपदस्य विधीयमानार्थ स्वीकारे आगमानाम् अपि ग्रहणं भवति। एवं च टीत् कीत् मिदादिषु आगमेषु सवर्णग्रहणस्य प्रसक्तिरेव नास्ति। अतः तदर्थं वार्तिकारम्भो विफलः स्यात्। विधीयमानानाम् आगम आदेशादीनां सवर्णग्रहणवारणाय भाष्यकृता भाव्यमानेन सवर्णग्रहणं न इति परिभाषा ज्ञापिता। परिभाषा ज्ञापन द्वारा एतद् दूषणं वारितं। यदि प्रत्ययपदं विधीयमानपरं स्यात् तर्हि भाष्यस्य परिभाषा बोधन द्वारा समाधानम् असंगतं स्यात्। अतः नागेशस्य मतं समीचीनम् एवं च दीक्षितस्य मतं न समीचीनम् इति प्रतिभाति। ज्यादादियसः सूत्रे आद्ग्रहणं भाव्यमान परिभाषायाः ज्ञापकम् इति विचारः उपस्थाप्यते। ज्यायानित्यत्र ज्य शब्दात् परस्य यस्वनु प्रत्ययस्य इकारस्य ज्यादादियसः इति सूत्रेण आकारो विधीयते। अत्र भाष्ये आशंकितं यत् आतिथ्यस्य स्थाने सूत्रे अतिथ्येव वक्तव्यम्। एवं च ज्य यशुन् इत्यत्र ईकारस्य का अकारादेशेपि अकस्सवर्ण दीर्घे इति सूत्रेण दीर्घादेशे ज्यायानिति रूपं सिद्ध्यति। अकार विधाने अतो गुणे इति सूत्रेण पररूपं स्यात्। अतः पररूप भयात् अतिथि न कृतम् इति उक्त्वा भाष्यकारेण पुनः उक्तं यत् विधीयमानस्य अकारस्य अणुदित् सूत्रबलेन सवर्णस्य बोधकत्वात् अकारेण आकारस्यापि उपस्थितिः स्यात्। तथा च अन्तरतम्यात् यशुनु प्रत्ययस्य दीर्घ इकारस्य दीर्घ अकारादेशः स्यात्। तथा च आकार विधान सामर्थ्यात् भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषां ज्ञापयति इति भाष्ये उक्तम्। ज्ञापितायां परिभाषायां तु अकारादेशस्य विधीयमानत्वात् सवर्णं न गृह्णाति। अतः सूत्रे आतिथि आदेशो विहितः। भाव्यमान परिभाषायाः प्रयोजनं विविच्यते। अणुदित् सूत्रे अप्रत्ययग्रहणेन अणुदित् सूत्रेण प्राप्तस्य स्ववर्ण ग्रहणस्य सवर्ण ग्रहणस्य निषेधो भवति। किन्तु जातिपक्षे तादृश जात्यवच्छिन्नस्य व्यक्तिमात्रस्य ग्रहणं प्राप्तं। यथा अ इति उक्ते अत्वजातेः ग्रहणं स्यात्। एवं च अष्टादश भेदानां ग्रहणं भवति। तथा च अणुदित् सूत्रेण सवर्णवारणं न संभवति। अतः अत्र भाव्यमान परिभाषया सवर्णग्रहणं वारणीयम्। एवं च व्यक्तिपक्षेपि गुणाः अभेदकाः इति गुणानाम् अनुनासिकत्वादीनां भेदाभावात् निरनुनासिकेन अकारादिना सानुनासिकस्यापि ग्रहणं प्राप्तं। परन्तु अप्रत्ययग्रहणेन सवर्णग्रहणस्य वारणं भवितुं नार्हति। तथा च अत्रापि भाव्यमान परिभाषया सवर्णग्रहणं वारितम्। अस्याः परिभाषायाः स्वीकारात् एव घटवत् इत्यादौ नानुनासिकः वकारः इति नागेशेन उक्तम्। घटवत् इत्यत्र मादुपधायाश्च इति सूत्रेण
मकारस्य ओकारादेशो भवति। अत्र मकारस्य अनुनासिकत्वात् तस्य स्थाने विधीयमानः ओकारादेशोऽपि अनुनासिकः स्यात्, किन्तु अनया परिभाषया अननुनासिकवकारस्य आदेशो भवति। अजुदित इत्येव सिद्धे सूत्रे अणग्रहणस्य फलम् आलोच्यते। गुणाः अभेदकाः इति पक्षे अनुनासिक अननुनासिकयोः भेदो न वर्तते। तेन उभयविधानां यवलानां ग्रहणं भवति। अतः अणुदित सूत्रे अणग्रहणं विहाय अजग्रहणं कर्तव्यम्, अर्थात अजुदित सवर्णस्य चा प्रत्यय इति सूत्रं करणीयं स्यात्। अतः सूत्रे अणग्रहणस्य सामर्थ्यात् यणसु गुणानां भेदकत्वमेव ज्ञाप्यते इति केचन वदन्ति। नागेशेन एतद् मतं प्रत्याख्यातं, यतः भाव्यमान परिभाषया एव सवर्णग्रहणस्य वारण संभवे ज्ञापनाश्रयणं न समीचीनं न युक्तं प्रतिभाति। चोः कुसूत्रे चोः इत्यत्र कथम उदित्वम् इति विचारः उपस्थाप्यते। चोहकु इति सूत्रे उद्देश्ये प्रविष्टः चु शब्दः उपदेशे उकारस्य इत्संज्ञा विधीयते। उपदेशो नाम आद्योच्चारणम्। चोः इति अनुवादे आद्योच्चारण रूपस्य उपदेशस्य अभावात् कथम इत्संज्ञायाः प्रवृत्ति इति शंका जायते। वस्तुतः यं शंका न करणीया। अन्येषु व्याकरणेषु येषाम् उदित संज्ञा विहिता तामेव संज्ञाम् आधृत्य अत्रापि पाणिनिना उदित संज्ञा व्यवहृता। उपदेश शब्दस्य करणघयन्त पक्षे उपदेश शब्दस्य अर्थो भवति शास्त्रम्। अतः अनुवादस्यापि शास्त्रत्वेन चः इत्यत्र इत्संज्ञा प्रवर्तते। अत्र न कश्चन दोषः। उदिच्छु सवर्णबोध प्रकारः निर्णीयते। उकार इत्संज्ञकेषु कुचु टुतु पु इत्यादिषु समुदायः उदित भवति। समुदायस्य स्थान प्रजत्न भेदात् विभिन्न स्थानिकत्वात् सवर्ण संज्ञा एव न प्राप्नोति। इस संज्ञक उकार विशिष्टः कुचु टुतु पु इत्यादि रूप समुदाय सवर्णिनः अप्रसिद्धा। अतः येषां सवर्ण ग्राहकता कथम इति शंका जायते। वस्तुतः अत्र अवयवभूतानां ककारादीनां सवर्ण्यम् आदाय सवर्ण ग्राहकता विवक्षिता। इत्थं व्याख्यानं समाप्तं। पाठ्यांशः उपस्थाप्यते। अणुदित सवर्णस्य चा प्रत्यय इति सवर्णग्राहकं सूत्रम्। अणुदित इति संज्ञासूत्रम्। दीक्षितमते प्रत्यय शब्दः विधीयमानार्थपरकः। प्रतीयते विधीयते इति प्रत्ययः न प्रत्ययः अप्रत्ययः अभिधीयमानः इति अर्थः। नागेशमते प्रत्ययपदं प्रत्ययसंज्ञकपरम्। आगम आदेशादीनां ग्रहणाय भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषा ज्ञापिता। ज्यादाद्यसः इति सूत्रे आत् ग्रहणं भाव्यमान परिभाषां ज्ञापयति। जातिपक्षे भाव्यमान परिभाषया अणग्रहणं वारणीयम्। अविधीयमानो अण् सवर्णस्य बोधकम्। उदिच्च इत्यत्र अप्रत्ययः इति न संबध्यते। विधीयमानः अभिधीयमानः सर्वोपि उदित सवर्णग्राहको भवति। अन्येषु व्याकरणेषु अपि कुचु टुतु पु इत्यादीनाम् उदित संज्ञा कृता। स्थान प्रजत्न भेदात् समुदाय सवर्णिनो अप्रसिद्धः। एवं च अवयवभूतानां ककारादीनां सवर्ण्यम् आदाय
सवर्णग्राहकता स्वीकरणीया इति सम्।